श्रीगणेशाय नमः। अथ रुद्राष्टाध्यायी पाठः। षडङ्गन्यासः। ॐ मनोजूतृजुखतामाजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुंसमिमं दधातु। विश्वे देवाः सैह मादयं तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखाशम्म जिह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानां मासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् संबाहुभ्यान्धमति सम्पतत्रैर्द्या वा भूमि जनयं देव एकः। ॐ नेत्रत्रयाय वौषठ। ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्युद्रभामिनो वधीरः विखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। भगवते श्री साम्बु सदाशिवाय नमः। अथ प्रथमोऽध्यायः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचीभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सच्छन्दाः सूचीभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरे रथयो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः शामजजु गुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वा निवजन्मनुख्या नेनीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात् अतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम्। उतामृतत्वस्य सानो जदन्ये नातिरोहति एतावानस्य महिमातो जायास्य पूरुखः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुखः पादोष्येहा भवत्पुनः ततो बिख्वं व्यक्रामत्सा नसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः संभृतं प्रखदाज्यं पशुंस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे के चोभयादतः गावोह जग्गिरे तस्मात् तस्माज्जाता अजावयः। तं जज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च जे यत्पुरुखं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवध्नन् पुरुखं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यतेयनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण। हरिः ॐ आसुः सिसानो बृखभो न भीमो घनाघनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेन जिष्णुना द्युत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयतत सहध्वं युधो नरैखुहस्तेन विष्णा सैखुहस्तैहै सनिखङ्गिभिर्वसीस गुंसृष्टा स युध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षो हामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिणो युधा जयन्नस्माकमेद्यवितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदङ्गोभिदं वज्रबाहुं जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाडयुध्यो अस्माकगुं सेना अवतु प्रियुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो। जन्त्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दोग्रम् महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धरेखयमघवन्ना युधान्युसत्त्वनां मामकानां मनागुंसि उद्वृत्तहन् वाजिनान् वाजिनान्युद्रथानान् जयन्तां जन्तुघोखाः अस्माकमिन्द्रः समृते खुद्वजे सुस्माकं या इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवता हवेखु अमीखां चित्तं प्रतिलोभयन्ति ग्रहाणाङ्गानप्वे परेहि अभिप्रेहि निर्दह हृसुशोके रन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य स्वमामीखा कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नाधृष्या यथा सत असौ जासेनामरुतः परेषामभ्येति न ओजसा स्पर्धमाना ताङ्गुहततमसापवृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता वविहृतं वातजूतो जो अभिरक्षति त्मना प्रजाः पुपोख पुरुधा विराजति उद्युतञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यम्बेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुं स्वर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्विष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानां मुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जददगच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वशे तरणिर्विश्वदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्या कर्तोर्विततगुं सञ्जभार यद्देदयुक्तहरितः सदस्थादाद्रात्री वा सस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृसदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बलमहा असि सूर्यबलादित्यमहा असि महस्ते सतो महिमापनश्यते धादेव महा असि बट्सूर्य सर्वसा महा असि सत्रादेव महा असि मनहा देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निर्गुंहसः पिपृता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमर्तन्मृतं च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन्। हरिः ॐ ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतौत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिकुं गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्योद्धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चेन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुं हेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमलक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्तु विश्वतः। अथौ ज इखुदिस्तवारे अस्मिन्निधेहि तम् अवतत्यधनुष्टगुं सहस्राक्ष सते खुदे निशीर्यशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाया नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानोपधिः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वैखुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्पिञ्जरायत्युखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिने नानां पतये नमो नमो भविष्यहेत्यै जगतां पतये नमो नमो रुद्राया ततायिने क्षेत्राणां पतये नमो नमः। सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिविष्कृता यौखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः। उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः। कृत्स्नाय तया धावते सत्त्वनां पतये नमो नमः। सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः। सृकायिभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः। नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः। इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः। आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः। स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः। शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः। आव्याधिनीभ्यो विविधन्तीभ्यश्च वो नमो नमः। उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः। क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः। स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः। स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः। सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः। कपर्दिने च विप्तकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सिपिविष्टाय च नमो मीडुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिखीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः। आसवे चाजिराय च नमः। शीघ्राय च शीभ्याय च नमः। ऊर्म्याय चावस्वन्याय च नमो। नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय चापरजाय च नमो मध्यमाय चापगलिभ्याय च नमो जघन्याय च बुधन्याय च नमः। सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः। श्लोक्याय चावसान्याय च नमः। ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः। स्रवाय च प्रतिसर्वाय च नमः। आसुखेणाय चासुरताय च नमः। सूराय च बभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः। स्वायुधाय च सुधन्वने च नमः। श्रुत्याय च पथ्याय च नमः। काट्याय च नीप्याय च नमः। कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः। कूप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः। सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः। संगवे च पशुपतये च नमः। उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। संभवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च नमः। पार्जाय च वार्जाय च नमः। प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः। सस्प्याय च फेन्याय च नमः। सिकत्याय च प्रवाजाय च नमः। किगुंशिलाय च क्षणाय च नमः। कपर्दिने च पुलस्तये च नमः। हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः। काट्याय च गह्वरेष्ठाय च नमः। शुष्क्याय च हरित्याय च नमः। पागुंसभ्याय च जरस्याय च नमो लोप्याय चोलप्याय च नमः। ऊर्व्याय च सूर्व्याय च नमः। पर्णाय च पर्णसदाय च नमः। उद्गुर्माणाय चाभिघ्नते च नमः। आखिदते च प्रखिदते च नमः। इकुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वहकिरिकेभ्यो देवानां गुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो वीक्षणत्केभ्यो नम आनिर्हतेभ्यः। द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानां मेषां पशूनां मा भीर्मां रोङ्मोचनः किञ्चना ममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः। यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भीखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे। परिनो रुद्रस्य हेतिर्वृणुक्तु परितेखस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुखवीडवस्तोकायतन याय मृड मीडुष्टम शिवतम शिवो नः सुमना भव। परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं बिभृदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः। जास्ते सहस्रगुं हेतयो निवस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाहुवो तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेखागुं सहस्रयोजने बधन्वानि तन्मसि। अस्मिन् महत्यर्णवे अंतरिक्षे भवा अधि तेखागुं सहस्रयोजने बधन्वानि तन्मसि। नीलग्रीवाः अस्तिकण्ठाद्दिवगुं रुद्रा अपस्त्रिताः तेखागुं सहस्रयोजने बधन्वानि तन्मसि। नीलग्रीवाः अस्तिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रयोजने वधन्वानि तन्मसि। जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रयोजने वधन्वानि तन्मसि। जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रयोजने वधन्वानि तन्मसि। जे पथां पथि रक्षय ऐलवृदा आयुरुधः तेखागुं सहस्रयोजने वधन्वानि तन्मसि। जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः तेखागुं सहस्रयोजने वधन्वानि तन्मसि। जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रयोजने वधन्वानि तन्मसि। ज एतावन्तश्च भूयागुं सस्तदिशो रुद्रा वितस्थिरे तेखागुं सहस्रयोजने वधन्वानि तन्मसि। नमोऽस्तु रुद्रेभ्यो जे दिविजेखां बर्हिमिखवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिख्मो जश्चनो द्वेष्टितमेखाञ्जम्बे दध्मः। नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिख्मो जश्चनो द्वेष्टितमेखाञ्जम्बे दध्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखा मन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर्दशोर्द्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मोजश्चनो द्वेष्टितमेखाञ्जं वेदधमः। ॐ स्वः ॐ भुवः ॐ भूः। हरिः ॐ वयगुं सोमव्रते तव वनस्तनूकु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकम् यथा नो वस्य सस्कृद्यथानः श्रेयसस्करद्यथानो व्यवसाययात्। भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम्म सुखं मेखाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः। एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवतदधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः। त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं यद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं। शिवो नामाशिश्रुदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसिः। निवर्तयाम्या युखैनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहुवाश्चाभियुगवाच विक्षिपः स्वाहा। अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतस्नाभ्यामीशानमन्युना महादेवमन्तः परिशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिङ्गिनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवश्यकण्ठगुं रुद्रस्यान्तः पार्श्व्य महादेवस्य जत्कित्सर्वस्य वनिष्ठुः पशुपतेः पुरीतत। लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचै स्वाहा त्वचै स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचै स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निष्कृत्ते स्वाहा प्रायश्चित्ते स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा। हरिः ॐ वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रशीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम्। प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम्। ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम्। ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जदनेन कल्पन्ताम्। सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्पन्ताम्। ऋतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जदनेन कल्पन्ताम्। जनता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रीरं च मे लयश्च मे जदनेन कल्पन्ताम्। सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रियश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम्। ऊर्क च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे जयत्रञ्च म औद्विद्यञ्च मे जदनेन कल्पन्तां रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चित्तञ्च मे नञ्च मे छुच्च मे जदनेन कल्पन्तां वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च म रिद्धञ्च म रिद्धिश्च मे कृप्तञ्च म कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्तां व्रीहयश्च वै जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्र्यङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्तां अस्मा च मे मृतिका च मे गिर्यश्च मे पर्वताश्च मे शिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे जदनेन कल्पन्तां अग्निश्च म आपश्च मे बीरुधश्च म औषध्यश्च मे कृष्णपच्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जदनेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिया च मे गतिश्च मे जदनेन कल्पन्तां अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदनेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्तां पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समा च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्तां अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मोपागुंसुश्च मे अन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्तां आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्तां श्रुतश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्तां अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयो दिशश्च मे जदनेन कल्पन्तां वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जदनेन कल्पन्तां एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जदनेन कल्पन्तां चतस्रश्च मे टौश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्तां त्र्यविश्च मे त्र्यवी च मे दित्यवाट् च मे दित्योहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवाट् च मे तुर्जोहि च मे जदनेन कल्पन्तां पष्टवाट् च मे पष्टोहि च म उक्षा च मे वसा च म ऋखवश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा हर्पतये स्वाहा हेमुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा आन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्राय जनता सजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय। आयुर्जज्ञेन कल्पतां, प्राणो जज्ञेन कल्पतां, चक्षुर्जज्ञेन कल्पतां, पुंश्रोत्रं जज्ञेन कल्पतां, वाग्जज्ञेन कल्पतां, मनोजज्ञेन कल्पतां, मात्मा जज्ञेन कल्पतां, ब्रह्मा जज्ञेन कल्पतां, ज्योतिर्जज्ञेन कल्पतां, गुंस्वर्जज्ञेन कल्पतां, पृष्ठं जज्ञेन कल्पतां, यज्ञो जज्ञेन कल्पतां, स्तोमश्च यजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहद्युष्णिहा ककुप्सूचीभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचीभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरे रथयो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे क्षुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः साम यजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वा निवजन्मनुख्या नेनीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात् अतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्ने नातिरोहति एतावानस्य महिमातो ज्यायास्य पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येहा भवत्पुनः ततो बिह्वं व्यक्रामत्सा सना नसने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः संभृतं प्रखदाज्यम् पशुंस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचोभयादतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः। तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च ये यत्पुरुषं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो शासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान्। अवध्नन् पुरुखं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यतेयनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा। जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्। जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनोऽप्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण। हरिः ॐ। आसुः सिसानो बृखभो न भीमो घनाघनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेन जिष्णुना द्युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत सहध्वं युधो नरैखुहस्तेन विष्णा सैखुहस्तैहै सनिखङ्गिभिर्वसीस गुंसिष्टा सयुध इन्द्रो गणेन्न सगुंसिष्टजित्सोमपाबाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिणो युधा जयन्नस्माकमेद्यवितारथानां बलविज्ञाय स्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाडयुध्यो अस्माकगुं सेना अवतु प्रियुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दोग्रह्म महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धरेखयमघवन्ना युधान्युत्सत्त्वनां मामकानां मनागुंसि उद्वृत्तहन् वाजिनान् वाजिनान्युद्रथानान् जयन्तां जन्तुघोखाः अस्माकमिन्द्रः समृते खुद्वजे सुस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवता हवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दह हृसुशोके रन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य स्वमामीखा कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नाधृष्या यथा सथ असौ जासेनामरुतः परेषामभ्येति न ओजसा स्पर्धमाना ताङ्गुहततमसापवृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। हरिः ॐ। बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता वविहृतं वातजूतो जो अभिरक्षति त्मना प्रजाः पुपोख पुरुधा विराजति उद्युतञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यं वेनश्चित्रं देवानां। तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे। अयं वेनश्चोदयत्कृष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति। चित्रं देवानां मुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुषस्ति विश्वानरः सविता देव एतु। अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जददकच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्र ते वशे तरणिर्विश्वदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्या कर्तोर्विततगुं संजभार यद्देदयुक्तहरितः सदस्थादाद्रात्रीवासस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे। अनन्तमन्यदृसदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बलमहा असि सूर्य बलादित्य महा असि महस्ते सतो महिमापनश्यते धादेव महा असि वर्षूर्ज सर्वसा महा असि सत्रादेव महा असि मनहा देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निर्गुंहसः विप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मृतं च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन्। हरिः ॐ। ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतौत इखवे नमः बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिकुं गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्योद्धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चेन गुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखा गुं हेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम जास्सते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मि दुष्टमहस्ते बभूवते धनुः तयास्मानुष्वतस्तमलक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्तु विश्वतः अथौ ज इखुदिस्तवारे अस्मिन्निधेहि तम् अवतत्यधनुष्टगुं सहस्राक्ष सते खुदे निसीर्यशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाया तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधिः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वैखुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जरायत्युखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो। भवष्यहेत्यै जगतां पतये नमो नमो रुद्राया ततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिविष्कृतायोषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः सृकायिभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविधन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सिपिविष्टाय च नमो मीरुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिखीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगलिभ्याय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुखेणाय चासुरताय च नमः सूराय चाबभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो विघ्र्याय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रवाजाय च नमः किगुंशिलाय चक्षणाय च नमः कपर्दिने च। पुलस्तये च नम हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गहुरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च जरस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुर्माणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानां गुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो वीक्षणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानां मेषां पशूनां मा भीर्मां किंचना ममत इमा रुद्राय तव शेकप्रतिनेच्छयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भीखजी शिवा ऋतश्च भीखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणुक्तु परितेखस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुखवीडवस्तोकायतन याय मृड मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं बिभृदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो निवस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाहुवो तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेखागुं सहस्रयोजने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अंतरिक्षे भवा अधि तेखागुं सहस्रयोजने बधन्वानि तन्मसि नीलग्रीवाः अस्तिकण्ठा दिवगुं रुद्रा अपसृताः तेखागुं सहस्रयोजने बधन्वानि तन्मसि नीलग्रीवाः अस्तिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुसस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुरुधः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रतरन्ति सृकाहस्तानि खङ्गिणः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुं सस्तदिशो रुद्रा वितस्थिरे तेखागुं सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखां बर्हिमिखवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिख्मोजश्चनो द्वेष्टितमेखाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिख्मो जश्चनो द्वेष्टितमेखाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखा मन्नमिखवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिख्मो जश्चनो द्वेष्टितमेखाञ्जम्बे दध्मः ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव वनस्तनूकु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकं यथा नो वस्य सस्कृद्यथानः श्रेयसस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम्म सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवतदधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं यद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामाशिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसिः निवर्तयाम्या युखैनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासंवाश्चाभियुगवाच विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतस्नाभ्यामीशानमन्युना महादेवमन्तः परिषब्बेनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिङ्गिनिकोश्याभ्याम्। उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवश्यकण्ठ्यगुं रुद्रशान्तः पार्श्व्य महादेवस्य जत्कित्सर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचै स्वाहा त्वचै स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचै स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्ते स्वाहा प्रायश्चित्ते स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा। हरिः ओम। वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रशीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम्। प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम्। ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम्। ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जदनेन कल्पन्ताम्। सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्पन्ताम्। ऋतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जदनेन कल्पन्ताम्। जनता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रीरं च मे लयश्च मे जदनेन कल्पन्ताम्। सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रियश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम्। ऊर्क च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे जयत्रं च मे औद्भिद्यं च मे जदनेन कल्पन्ताम्। रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चित्तं च मे नं च मे छुच्च मे जदनेन कल्पन्ताम्। वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मे ऋद्धं च मे ऋद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम्। ब्रीहयश्च वे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्र्यङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम्। अस्मा च मे मृतिका च मे गिर्यश्च मे पर्वताश्च मे शिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जदनेन कल्पन्ताम्। अग्निश्च मे आपश्च मे बीरुधश्च मे औषध्यश्च मे कृष्णपच्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम्। वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इत्या च मे गतिश्च मे जदनेन कल्पन्ताम्। अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम्। मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम्। पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समा च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्तां अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मोपागुंसुश्च मे अन्तर्जामश्च महेन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्तां आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्तां श्रुतश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्तां अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयो दिशश्च मे जदनेन कल्पन्तां वृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जदनेन कल्पन्तां एका च मे तिस्रश्च मे पंच च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जदनेन कल्पन्तां चतस्रश्च मे टौश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्तां त्र्यविश्च मे त्र्यवि च मे दित्यवाट् च मे दित्योहि च मे पंचाविश्च मे पंचावि च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवाट् च मे तुर्जोहि च मे जदनेन कल्पन्तां पष्टवाट् च मे पष्टोहि च म उक्षा च मे वसा च म इखवश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा हर्पतये स्वाहा हेमुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा आन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्रा यजन्ता सजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पतां पुंश्रोत्रं जज्ञेन कल्पतां वाग्जज्ञेन कल्पतां मनोजज्ञेन कल्पतां मात्मा जज्ञेन कल्पतां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पतां गुंस्वर्जज्ञेन कल्पतां पृष्ठं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा। हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टोमस्सदन्धसः दृढाचिदारुजेवसु अभीखुणः सखीनामविता जरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रवन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः सन्वरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु। अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम्। सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारात हव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमाशुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनी यच्छानः सर्मसप्रथाः आपोहिष्टा मयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतिरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनजथाचनः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षामा शान्तिरेधि धृते दृगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते दृगुंहमां योक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप औषधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय औषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ॐ विष्णोरराटमसि विष्णोः स्नप्थेस्तो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवश्यमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्योऽघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा। ॐ शिवो नामाशिष्वधितस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आशुव। ॐ द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानां गुंरसो यस्सां सर्वेषां मे वैनमेतद् वेदानां गुंरसेनाभिखिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु। ॐ यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्री रुद्रीपाठ सहित रुद्राभिषेक कर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम। ॐ श्री सांब सदा शिवार्पणमस्तु। अथ उत्तरन्यासः। ॐ मनोजूत्रिजुखतामाजस्य बृहस्पतिर्यज्ञमिमन्तनो त्वरिष्टं यज्ञगुं शमिमं दधातु विश्वे देवा सह्यमादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जिह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानां मासन्न पात्रं जनयन्त देवाः। ॐ शिखायै वषठ। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् संबाहुभ्यान्दमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषठ। ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुद्रभामिनो बधीर्हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री साम्ब सदा शिवाय नमः। उमा महेश्वराभ्यां नमः।